ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्यां विंशः पाठः। विंशः अकारान्तः पुल्लिङ्गः विंशशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। विंशः विशेषणं, पाठः विशेष्यः। विंशतेः पूरणः विंशः। 20वां पाठ। भागीरथी ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः प्रथमा विभक्तिः एकवचनं। भागीरथी। अहो पावनी भगवती भागीरथी। अहो अव्ययः पावनी ईकारान्तः स्त्रीलिङ्गः पावनी शब्दः प्रथमा विभक्तिः एकवचनं। भगवती ईकारान्तः स्त्रीलिङ्गः भगवती शब्दः प्रथमा विभक्तिः एकवचनं। भागीरथी ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः प्रथमा विभक्तिः एकवचनं। पावनी भगवती विशेषणे, भागीरथी विशेष्यः। ओहो भगवती भागीरथी पवित्र है। पुण्यं गंगायाः दर्शनं नामस्मरणमपि। पुण्यम अकारान्तः नपुंसकलिङ्ग पुण्यशब्दः प्रथमा विभक्तिः एकवचनं। गंगायाः आकारान्तः स्त्रीलिङ्गः गंगाशब्दः षष्ठी विभक्तिः एकवचनं। दर्शनम् अकारान्तः नपुंसकलिङ्ग दर्शनशब्दः प्रथमा विभक्तिः एकवचनं। नामस्मरणम् अकारान्तः नपुंसकलिङ्ग नामस्मरणशब्दः प्रथमा विभक्तिः एकवचनं। अपि अव्ययः। पुण्यं विशेषणं, दर्शनं विशेष्यः, नामस्मरणं विशेष्यः। नाम्नः स्मरणं नामस्मरणम्। गंगा का दर्शन पुण्य है, नामस्मरण भी। किं पुनः अस्याः निर्मले जले स्नानं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनं। पुनः अव्ययः। अस्याः सर्वनाम स्त्रीलिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं। निर्मले अकारान्तः नपुंसकलिङ्ग निर्मल शब्दः सप्तमी विभक्तिः एकवचनं। जले अकारान्तः नपुंसकलिङ्ग जल शब्दः सप्तमी विभक्तिः एकवचनं। स्नानम् अकारान्तः नपुंसकलिङ्ग स्नान शब्दः प्रथमा विभक्तिः एकवचनं। निर्मले विशेषणं, जले विशेष्यः। इसके निर्मल जल में स्नान करना तो क्या कहें। हिमालयात् गंगा नदी प्रभवति। हिमालयात् अकारान्तः पुल्लिङ्गः हिमालय शब्दः पंचमी विभक्तिः एकवचनं। गंगा नदी ईकारान्तः स्त्रीलिङ्गः गंगा नदी शब्दः प्रथमा विभक्तिः एकवचनं। प्रभवति प्र उपसर्गपूर्वक भूसत्तायां धातुः लट् लकार प्रथम पुरुषः एकवचनं। गंगा च सा नदी च गंगा नदी। गंगा नदी हिमालय से उत्पन्न होती है। तदुद्गम स्थानम आच्छादितं सर्वतः हिमेन। तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। उद्गम स्थानम अकारान्तः नपुंसकलिङ्ग उद्गम स्थान शब्दः प्रथमा विभक्तिः एकवचनं। आच्छादितम् अकारान्तः नपुंसकलिङ्ग आच्छादित शब्दः प्रथमा विभक्तिः एकवचनं। सर्वतः अव्ययः। हिमेन अकारान्तः पुल्लिङ्गः हिम शब्दः तृतीया विभक्तिः एकवचनं। तत् आच्छादितं विशेषणे उद्गमस्थानं विशेष्यः। वह उद्गम स्थान सब ओर से बर्फ से ढका हुआ है। प्रथमं पश्चिमां दिशां प्रति सा किंचिदन्तरं वहति। प्रथमम् अकारान्तः नपुंसकलिङ्ग प्रथम शब्दः प्रथमा विभक्तिः एकवचनं। पश्चिमाम् आकारान्तः स्त्रीलिङ्गः पश्चिमा शब्दः द्वितीया विभक्तिः एकवचनं। दिशा दिशाम् आकारान्तः स्त्रीलिङ्गः दिशा शब्दः द्वितीया विभक्तिः एकवचनं। प्रति अव्ययः। सा सर्वनाम स्त्रीलिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। किंचित् अव्ययः। अन्तरम् अकारान्तः नपुंसकलिङ्ग अंतर शब्दः द्वितीया विभक्तिः एकवचनं। वहति
वह प्रापणे धातुः लट्लकार प्रथमपुरुषः एकवचनम्। पश्चिमां विशेषणं दिशां विशेष्यः। पहले वह पश्चिम दिशा की ओर थोड़ा अंदर बहती है। तत्र तस्याः प्रवाहः अल्पः विद्यते। तत्र अव्ययः तस्याः सर्वनाम स्त्रीलिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं प्रवाहः अकारान्तः पुल्लिङ्गः प्रवाह शब्दः प्रथमा विभक्तिः एकवचनम् अल्पः अकारान्तः पुल्लिङ्गः अल्पशब्दः प्रथमा विभक्तिः एकवचनं विद्यते विदसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनम्। अल्पः विशेषणं प्रवाहः विशेष्यः। वहाँ उसका प्रवाह कम है। अनन्तरं दक्षिणां दिशाम् उद्दिश्य सा महता वेगेन अवतरति हिमालयात्। अनन्तरम् अकारान्तः नपुंसकलिङ्ग अनन्तरशब्दः प्रथमा विभक्तिः एकवचनं दक्षिणाम् आकारान्तः स्त्रीलिङ्गः दक्षिणाशब्दः द्वितीया विभक्तिः एकवचनं दिशाम् आकारान्तः स्त्रीलिङ्गः दिशाशब्दः द्वितीया विभक्तिः एकवचनम् उद्दिश्य अव्ययः सा सर्वनाम स्त्रीलिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनं वेगेन अकारान्तः पुल्लिङ्गः वेगशब्दः तृतीया विभक्तिः एकवचनम् अवतरति अवपूर्वक त्रिप्लवनसन्तरणयोः धातुः लट्लकार प्रथमपुरुषः एकवचनं हिमालयात् अकारान्तः पुल्लिङ्गः हिमालय शब्दः पंचमी विभक्तिः एकवचनम्। दक्षिणां विशेष्यः दिशां दक्षिणां विशेषणं दिशां विशेष्यः महता विशेषणं वेगेन विशेष्यः। बाद में वह हिमालय से दक्षिण दिशा की ओर बहुत वेग से बहती है। तत्र शुभ्रेभ्यः प्रस्तरेभ्यः तस्याः जलौघः पतति अधः शुभ्रेषु प्रस्तरेषु। तत्र अव्ययः शुभ्रेभ्यः अकारान्तः पुल्लिङ्गः शुभ्रशब्दः पंचमी विभक्तिः बहुवचनं प्रस्तरेभ्यः अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः पंचमी विभक्तिः बहुवचनं तस्याः सर्वनाम स्त्रीलिंग तत्शब्दः षष्ठी विभक्तिः एकवचनं जलौघः अकारान्तः पुल्लिङ्गः जलौघ शब्दः प्रथमा विभक्तिः एकवचनं पतति पत्तलरी गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनम् अधः अव्ययः शुभ्रेषु अकारान्तः पुल्लिङ्गः शुभ्रशब्दः सप्तमी विभक्तिः बहुवचनं प्रस्तरेषु अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः सप्तमी विभक्तिः एकवचनम्। शुभ्रेभ्यः विशेषणं प्रस्तरेभ्यः विशेष्यः शुभ्रेषु विशेषणं प्रस्तरेषु विशेष्यः। वहाँ उसका प्रवाह सफ़ेद पत्थरों से नीचे सफ़ेद पत्थरों पर गिरता है। एतादृशाः बहवः प्रपाताः तत्र दृश्यन्ते। एतादृशाः अकारान्तः पुल्लिङ्गः एतादृशशब्दः प्रथमा विभक्तिः बहुवचनं बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं प्रपाताः अकारान्तः पुल्लिङ्गः प्रपातशब्दः प्रथमा विभक्तिः बहुवचनं तत्र अव्ययः दृश्यन्ते दृशिर्प्रेक्षणे धातुः लट्लकार प्रथमपुरुषः बहुवचनम्। एतादृशाः बहवः विशेषणे प्रपाताः विशेष्यः। वहाँ इस प्रकार के बहुत प्रपात दिखते हैं। बहुरमणीयाः ते क्षिपन्ति जलस्य तुषारान् इतस्ततः कुर्वन्ति च महान्तं रवम्। बहुरमणीयाः अकारान्तः पुल्लिङ्गः बहुरमणीय शब्दः प्रथमा विभक्तिः बहुवचनं ते सर्वनाम पुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं क्षिपन्ति क्षिप प्रेरणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं जलस्य अकारान्तः नपुंसकलिङ्ग जलशब्दः षष्ठी विभक्तिः बहुवचनं तुषारान् अकारान्तः पुल्लिङ्गः तुषारशब्दः द्वितीया विभक्तिः बहुवचनं इतस्ततः अव्ययः कुर्वन्ति डुक्रियकरणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं च अव्ययः महान्तं
तकारान्तः पुल्लिङ्गः महत् शब्दः द्वितीया विभक्तिः बहुवचनं। रवम् अकारान्तः पुल्लिङ्गः रवशब्दः द्वितीया विभक्तिः एकवचनं। महान्तं विशेषणं रवं विशेष्यः। बहुत सुंदर वे पानी की छींटों को इधर उधर फेंकते हैं और महान शब्द को करते हैं। अग्रे पूर्वां दिशां प्रति परिवर्तते गंगायाः प्रवाहः। अग्रे अकारान्तः नपुंसकलिंग अग्रशब्दः सप्तमी विभक्तिः एकवचनं। पूर्वां आकारान्तः स्त्रीलिंगः पूर्वा शब्दः द्वितीया विभक्तिः एकवचनं। दिशां आकारान्तः स्त्रीलिंगः दिशा शब्दः द्वितीया विभक्तिः एकवचनं। प्रति अव्ययः परिवर्तते परिपूर्वक वृत्तुवर्तने धातुः लट् लकार प्रथमपुरुषः एकवचनं। गंगायाः आकारान्तः स्त्रीलिंगः गंगा शब्दः षष्ठी विभक्तिः एकवचनं। प्रवाहः अकारान्तः पुल्लिंगः प्रवाह शब्दः प्रथमा विभक्तिः एकवचनं। पूर्वां विशेषणं दिशां विशेष्यः। आगे गंगा का प्रवाह पूर्व दिशा की ओर मुड़ता है। तत्र समभूमिं सा प्राप्नोति बहूनि अन्यानि स्रोतांसि च तया संगच्छन्ति। तत्र अव्ययः समभूमिं इकारान्तः स्त्रीलिंगः समभूमि शब्दः द्वितीया विभक्तिः एकवचनं। सा सर्वनाम स्त्रीलिंग तत्शब्दः प्रथमा विभक्तिः एकवचनं। प्राप्नोति प्रपूर्वक आप्लुरि व्याप्तो धातुः लट् लकार प्रथमपुरुषः एकवचनं। बहूनि उकारान्तः नपुंसकलिंग बहुशब्दः प्रथमा विभक्तिः बहुवचनं। अन्यानि सर्वनाम नपुंसकलिंग अन्यत् शब्दः प्रथमा विभक्तिः बहुवचनं। स्रोतांसि सकारान्तः नपुंसकलिंग स्रोतस् शब्दः प्रथमा विभक्तिः बहुवचनं। च अव्ययः तया सर्वनाम स्त्रीलिंग तत् शब्दः तृतीया विभक्तिः एकवचनं। संगच्छन्ते संपूर्वक गम्लरि गतौ धातुः लट् लकार प्रथमपुरुषः बहुवचनं। बहूनि अन्यानि विशेषणे स्रोतांसि विशेष्यः। समाचासौ भूमिश्च समभूमिः ताम समभूमिम् वहाँ वह समतल भूमि को प्राप्त होती है और उसके साथ बहुत सारे दूसरे स्रोत मिलते हैं। तस्मिन् स्थले गंगायाः पात्रम् आयतं भवति। तस्मिन् सर्वनाम नपुंसकलिंग तत् शब्दः सप्तमी विभक्तिः एकवचनं। स्थले अकारान्तः नपुंसकलिंग स्थल शब्दः सप्तमी विभक्तिः एकवचनं। गंगायाः आकारान्तः स्त्रीलिंगः गंगा शब्दः षष्ठी विभक्तिः एकवचनं। पात्रम् अकारान्तः नपुंसकलिंग पात्र शब्दः प्रथमा विभक्तिः एकवचनं। आयतम् अकारान्तः नपुंसकलिंग आयत शब्दः प्रथमा विभक्तिः एकवचनं। भवति भूसत्तायां धातुः लट् लकार प्रथमपुरुषः एकवचनं। तस्मिन् विशेषणं स्थले विशेष्यः। आयतम विशेषणं पात्रम विशेष्यः। उस स्थल में गंगा का जलाशय विस्तृत होता है। जनाः तस्याः जलं कुल्याभिः क्षेत्राणि नयन्ति। जनाः अकारान्तः पुल्लिंगः जनशब्दः प्रथमा विभक्तिः बहुवचनं। तस्याः सर्वनाम स्त्रीलिंग तत् शब्दः षष्ठी विभक्तिः एकवचनं। जलम् अकारान्तः नपुंसकलिंग जलशब्दः द्वितीया विभक्तिः एकवचनं। कुल्याभिः आकारान्तः स्त्रीलिंगः कुल्या शब्दः तृतीया विभक्तिः बहुवचनं। क्षेत्राणि अकारान्तः नपुंसकलिंग क्षेत्र शब्दः द्वितीया विभक्तिः बहुवचनं। नयन्ति णीय प्रापणे धातुः लट् लकार प्रथमपुरुषः बहुवचनं। लोग उसके जल को नहरों के द्वारा खेतों को ले जाते हैं। अनेन प्रकारेण उभयतः प्रदेशान् सा समृद्धान् करोति। सस्यादिभिः अनेन सर्वनाम पुल्लिंग इदं शब्दः तृतीया विभक्तिः एकवचनं। प्रकारेण अकारान्तः पुल्लिंगः प्रकार शब्दः तृतीया विभक्तिः एकवचनं। उभयतः अव्ययः प्रदेशान् अकारान्तः पुल्लिंगः प्रदेश शब्दः द्वितीया विभक्तिः बहुवचनं। सा सर्वनाम स्त्रीलिंग तत् शब्दः प्रथमा विभक्तिः एकवचनं। समृद्धान् अकारान्तः पुल्लिंगः समृद्ध शब्दः द्वितीया विभक्तिः बहुवचनं। करोति डुक्रिय करणे धातुः लट् लकार प्रथमपुरुषः एकवचनं। सस्यादिभिः इकारान्तः पुल्लिंगः सस्यादि शब्दः तृतीया विभक्तिः बहुवचनं।
अनेन विशेषणं प्रकारेण विशेष्यः। समृद्धान विशेषणं प्रदेशान विशेष्यः। इस प्रकार वह दोनों ओर के प्रदेशों को फसलों से समृद्ध करता है। ग्रीष्मकाले अपि जलेन पूर्णमस्ति गंगायाः पात्रम्। ग्रीष्मकाले अकारान्तः पुल्लिङ्गः, ग्रीष्मकालशब्दः सप्तमी विभक्तिः एकवचनम्, अपि अव्ययः, जलेन अकारान्तः नपुंसकलिङ्ग जलशब्दः तृतीया विभक्तिः एकवचनं, पूर्णम् अकारान्तः नपुंसकलिङ्ग पूर्णशब्दः प्रथमा विभक्तिः एकवचनम्, अस्ति असभुवि धातुः लट्लकार प्रथमपुरुषः एकवचनं, गंगायाः आकारान्तः स्त्रीलिङ्गः गंगाशब्दः षष्ठी विभक्तिः एकवचनं, पात्रम् अकारान्तः नपुंसकलिङ्ग पात्रशब्दः प्रथमा विभक्तिः एकवचनं। पूर्णं विशेषणं पात्रं विशेष्यः। ग्रीष्मश्चासो कालश्च ग्रीष्मकालः, तस्मिन् ग्रीष्मकाले। गंगा का जलाशय ग्रीष्मकाल में भी जल से पूर्ण होता है। वाराणसी, प्रयागः, कान्यकुब्जम् इत्यादीनि समृद्धानि नगराणि अस्याः नद्याः तीरे वर्तन्ते। वाराणसी ईकारान्तः स्त्रीलिङ्गः वाराणसी शब्दः प्रथमा विभक्तिः एकवचनं, प्रयागः अकारान्तः पुल्लिङ्गः प्रयागशब्दः प्रथमा विभक्तिः एकवचनं, कान्यकुब्जम् अकारान्तः नपुंसकलिङ्ग कान्यकुब्ज शब्दः प्रथमा विभक्तिः एकवचनम्, इत्यादीनि इकारान्तः नपुंसकलिङ्ग इत्यादि शब्दः प्रथमा विभक्तिः बहुवचनं, समृद्धानि अकारान्तः नपुंसकलिङ्ग समृद्ध शब्दः प्रथमा विभक्तिः बहुवचनं, नगराणि अकारान्तः नपुंसकलिङ्ग नगर शब्दः प्रथमा विभक्तिः बहुवचनं, अस्याः सर्वनाम स्त्रीलिङ्ग इदं शब्दः षष्ठी विभक्तिः एकवचनं, नद्याः ईकारान्तः स्त्रीलिङ्गः नदी शब्दः षष्ठी विभक्तिः एकवचनं, तीरे अकारान्तः नपुंसकलिङ्ग तीरशब्दः सप्तमी विभक्तिः एकवचनं, वर्तन्ते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः बहुवचनम्। इति आदिर्येषां ते इत्यादिः, तानि इत्यादीनि। वाराणसी, प्रयाग, कन्नौज इत्यादि समृद्ध नगर उस नदी के तट पर हैं। पवित्राणि एतानि क्षेत्राणि प्रतिवर्षम् आगच्छन्ति भारतीयाः। पवित्राणि अकारान्तः नपुंसकलिङ्ग पवित्र शब्दः द्वितीया विभक्तिः बहुवचनं, एतानि सर्वनाम नपुंसकलिङ्ग एतद् शब्दः द्वितीया विभक्तिः बहुवचनं, क्षेत्राणि अकारान्तः नपुंसकलिङ्ग क्षेत्र शब्दः द्वितीया विभक्तिः बहुवचनं, प्रतिवर्षम् अव्ययः आगच्छन्ति आङ् पूर्वक गम्लि गतौ धातुः लट्लकार प्रथमपुरुषः बहुवचनं, भारतीयाः अकारान्तः पुल्लिङ्गः भारतीय शब्दः प्रथमा विभक्तिः बहुवचनं, पवित्राणि एतानि विशेषणे, क्षेत्राणि विशेष्यः। वर्षं वर्षं प्रति प्रतिवर्षम्। भारत में रहने वाले प्रतिवर्ष इन पवित्र स्थानों को आते हैं। प्रसिद्धा यमुना नदी प्रयागे गंगया संगच्छते। प्रसिद्धा आकारान्तः स्त्रीलिङ्गः प्रसिद्धा शब्दः प्रथमा विभक्तिः एकवचनं, यमुना आकारान्तः स्त्रीलिङ्गः यमुना शब्दः प्रथमा विभक्तिः एकवचनं, नदी ईकारान्तः स्त्रीलिङ्गः नदी शब्दः प्रथमा विभक्तिः एकवचनं, प्रयागे अकारान्तः पुल्लिङ्गः प्रयाग शब्दः सप्तमी विभक्तिः एकवचनं, गंगया आकारान्तः स्त्रीलिङ्गः गंगा शब्दः तृतीया विभक्तिः एकवचनं, संगच्छते संपूर्वक गम्लि गतौ धातुः लट्लकार प्रथमपुरुषः एकवचनं। प्रसिद्धा विशेषणं यमुना विशेष्यः। नदी विशेषणं। प्रसिद्ध यमुना नदी प्रयाग में गंगा के साथ मिलती है। तत्र यमुनायाः नीलं जलं गंगायाः च शुभ्रं जलं सम्मिलितं। तत्र अव्ययः यमुनायाः आकारान्तः स्त्रीलिङ्गः यमुना शब्दः षष्ठी विभक्तिः एकवचनं, नीलम् अकारान्तः नपुंसकलिङ्ग नीलशब्दः प्रथमा विभक्तिः एकवचनं, जलम् अकारान्तः नपुंसकलिङ्ग जलशब्दः प्रथमा विभक्तिः एकवचनं,
गंगायाः आकारान्तः स्त्रीलिङ्गः गंगाशब्दः षष्ठी विभक्तिः एकवचनं च अव्ययः शुभ्रं अकारान्तः नपुंसकलिङ्गः शुभ्रशब्दः प्रथमा विभक्तिः एकवचनं जलम् अकारान्तः नपुंसकलिङ्गः जलशब्दः प्रथमा विभक्तिः एकवचनं सम्मिलितम् अकारान्तः नपुंसकलिङ्गः सम्मिलितशब्दः प्रथमा विभक्तिः एकवचनं नीलं विशेषणं जलं विशेष्यः शुभ्रं विशेषणं जलं विशेष्यः। वहाँ यमुना का नीला जल और गंगा का सफेद जल मिले। बहु मनोहरः दृश्यते सः संगमः। बहु अव्ययः मनोहरः अकारान्तः पुल्लिङ्गः मनोहर शब्दः प्रथमा विभक्तिः एकवचनं दृश्यते दृशिर् प्रेक्षणे धातुः लट् लकार प्रथमपुरुषः एकवचनं सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं संगमः अकारान्तः पुल्लिङ्गः संगम शब्दः प्रथमा विभक्तिः एकवचनं मनोहरः विशेषणं संगमः विशेष्यः मनोहरः सः विशेषणे संगमः विशेष्यः। वह संगम बहुत मनोहर है मनोहर दिखता है। अनयोः प्रदेशे पुरा श्रीरामेण श्रीकृष्णेन च यत्किमपि अलौकिकं चेष्टितं तत्सर्वं जनाः स्मरन्ति। अनयोः सर्वनाम पुल्लिंग इदं शब्दः सप्तमी विभक्तिः द्विवचनं प्रदेशे अकारान्तः पुल्लिङ्गः प्रदेश शब्दः सप्तमी विभक्तिः एकवचनं पुरा अव्ययः श्रीरामेण अकारान्तः पुल्लिङ्गः श्रीराम शब्दः तृतीया विभक्तिः एकवचनं श्रीकृष्णेन अकारान्तः पुल्लिङ्गः श्रीकृष्ण शब्दः तृतीया विभक्तिः एकवचनं च अव्ययः यद् सर्वनाम नपुंसकलिङ्ग यत् शब्दः द्वितीया विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः द्वितीया विभक्तिः यद् सर्वनाम नपुंसकलिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम् अपि अव्ययः अलौकिकम् अकारान्तः नपुंसकलिङ्ग अलौकिक शब्दः प्रथमा विभक्तिः एकवचनं चेष्टितम् अकारान्तः नपुंसकलिङ्ग चेष्टित शब्दः प्रथमा विभक्तिः एकवचनं तत् सर्वनाम नपुंसकलिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं सर्वम् अकारान्तः नपुंसकलिङ्ग सर्वशब्दः द्वितीया विभक्तिः एकवचनं जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनं स्मरन्ति स्मृ आध्याने धातुः लट् लकार प्रथमपुरुषः बहुवचनं। प्राचीन काल में इन दोनों प्रदेशों में श्री राम और श्री कृष्ण के द्वारा जो कुछ भी असाधारण किया गया लोग उस सब को जानते हैं। अहो पावनम तस्य श्रवणम स्मरणम च। अहो अव्ययः पावनम अकारान्तः नपुंसकलिङ्ग पावन शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं श्रवणम् अकारान्तः नपुंसकलिङ्ग श्रवण शब्दः प्रथमा विभक्तिः एकवचनं तस्य सर्वनाम नपुंसकलिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं श्रवणम् अकारान्तः नपुंसकलिङ्ग श्रवण शब्दः प्रथमा विभक्तिः एकवचनं स्मरणम् अकारान्तः नपुंसकलिङ्ग स्मरण शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः। ओहो उसका सुनना और स्मरण करना पवित्र है। ततः शनैः शनैः तं तं प्रदेशं भागीरथी आक्रामति वंगदेशे च पुनः भवति दक्षिणवाहिनी। ततः अव्ययः शनैः शनैः अव्ययः तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं प्रदेशम् अकारान्तः पुल्लिङ्गः प्रदेश शब्दः द्वितीया विभक्तिः एकवचनं भागीरथी ईकारान्तः स्त्रीलिङ्गः भागीरथी शब्दः प्रथमा विभक्तिः एकवचनं आक्रामति आङ् पूर्वक क्रमुपाद विक्षेपे धातुः लट् लकार प्रथम पुरुषः एकवचनं
वङ्गदेशे अकारान्तः पुल्लिङ्गः वङ्गदेशशब्दः सप्तमी विभक्तिः एकवचनं च अव्ययः पुनः अव्ययः भवति भूसत्तायां धातुः लट्लकार प्रथमपुरुषः एकवचनं दक्षिणवाहिनी ईकारान्तः स्त्रीलिङ्गः दक्षिणवाहिनी शब्दः प्रथमा विभक्तिः एकवचनं तं तं विशेषणं प्रदेशं विशेष्यः दक्षिणवाहिनी विशेषणं भागीरथी विशेष्यः उसके बाद भागीरथी उस प्रदेश को घेरती है और फिर पश्चिम बंगाल में दक्षिण दिशा की ओर बहने वाली होती है। तत्र पूर्वसागरं सा प्राप्नोति तत्र अव्ययः पूर्वसागरम् अकारान्तः पुल्लिङ्गः पूर्वसागरशब्दः द्वितीया विभक्तिः एकवचनं सा सर्वनाम स्त्रीलिङ्ग तत्शब्दः प्रथमा विभक्तिः एकवचनं प्राप्नोति प्रपूर्वक आप्लृव्याप्तो धातुः लट्लकार प्रथमपुरुषः एकवचनं वहाँ वह पूर्व सागर को प्राप्त होती है। तद तस्याः मुखं शोभते बहुभिः प्रवाहैः तद सर्वनाम नपुंसकलिंग तद शब्दः प्रथमा विभक्तिः एकवचनं तस्याः सर्वनाम स्त्रीलिंग तद शब्दः षष्ठी विभक्तिः एकवचनं मुखम् अकारान्तः नपुंसकलिंग मुख शब्दः प्रथमा विभक्तिः एकवचनं शोभते शुभदीप्तौ धातुः लट्लकार प्रथमपुरुषः एकवचनं बहुभिः उकारान्तः पुल्लिङ्गः बहुशब्दः तृतीया विभक्तिः बहुवचनं प्रवाहैः अकारान्तः पुल्लिङ्गः प्रवाह शब्दः तृतीया विभक्तिः बहुवचनं तद विशेषणं मुखं विशेष्यः बहुभिः विशेषणं प्रवाहैः विशेष्यः वहाँ उसका मुख बहुत प्रवाहों से शोभित होता है। वंगदेशे गंगायाः पात्रं बहु विततं गभीरं च वर्तते वंगदेशे अकारान्तः पुल्लिङ्गः वंगदेश शब्दः सप्तमी विभक्तिः एकवचनं गंगायाः आकारान्तः स्त्रीलिङ्गः गंगा शब्दः षष्ठी विभक्तिः एकवचनं पात्रम् अकारान्तः नपुंसकलिंग पात्र शब्दः प्रथमा विभक्तिः बहुवचनं बहु उकारान्तः नपुंसकलिंग बहु शब्दः प्रथमा विभक्तिः एकवचनं विततम् अकारान्तः नपुंसकलिंग वितत शब्दः प्रथमा विभक्तिः एकवचनं गभीरम् अकारान्तः नपुंसकलिंग गभीर शब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः वर्तते वृतुवर्तने धातुः लट्लकार प्रथमपुरुषः एकवचनं विततं गभीरं विशेषणे पात्रं विशेष्यः। पश्चिम बंगाल में गंगा का जलाशय बहुत विस्तृत और गहरा होता है। तत्र संचरन्ति अग्निनौकाः इतस्ततः तत्र अव्ययः संचरन्ति संपूर्वक चरगति भक्षणयोः धातुः लट्लकार प्रथमपुरुषः बहुवचनं अग्निनौकाः आकारान्तः स्त्रीलिङ्गः अग्निनौका शब्दः प्रथमा विभक्तिः बहुवचनं इतस्ततः अव्ययः अग्नेः नौका अग्निनौका ताः अग्निनौकाः वहाँ अग्निनौकाएं इधर उधर घूमती हैं। तत्साधनैः जनाः वाणिज्यं कुर्वन्ति तत्साधनैः अकारान्तः पुल्लिङ्गः अकारान्तः नपुंसकलिंग तत्साधन शब्दः तृतीया विभक्तिः बहुवचनं जनाः अकारान्तः पुल्लिङ्गः जनशब्दः प्रथमा विभक्तिः बहुवचनं वाणिज्यम् अकारान्तः नपुंसकलिंग वाणिज्य शब्दः द्वितीया विभक्तिः एकवचनं कुर्वन्ति डुक्रियकरणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं उन साधनों से लोग व्यापार करते हैं। गंगायाः गभीरे जले वसन्ति मत्स्याः कूर्माः मकराः इति बहुविधाः प्राणिनः। गंगायाः आकारान्तः स्त्रीलिङ्गः गंगा शब्दः षष्ठी विभक्तिः एकवचनं गभीरे अकारान्तः नपुंसकलिंग गभीर शब्दः सप्तमी विभक्तिः एकवचनं जले अकारान्तः नपुंसकलिंग जल शब्दः सप्तमी विभक्तिः एकवचनं वसन्ति वसनिवासे धातुः लट्लकार प्रथमपुरुषः बहुवचनं मत्स्याः अकारान्तः पुल्लिङ्गः मत्स्य शब्दः प्रथमा विभक्तिः बहुवचनं कूर्माः अकारान्तः पुल्लिङ्गः कूर्म शब्दः प्रथमा विभक्तिः बहुवचनं मकराः अकारान्तः पुल्लिङ्गः मकर शब्दः प्रथमा विभक्तिः बहुवचनं इति अव्ययः बहुविधाः
अकारान्तः पुल्लिङ्गः बहुविधशब्दः प्रथमा विभक्तिः बहुवचनं प्राणिनः नकारान्तः पुल्लिङ्गः प्राणिन् शब्दः प्रथमा विभक्तिः बहुवचनं गभीरे विशेषणं जले विशेष्यः बहुविधाः विशेषणं प्राणिनः विशेष्यः वणिजो भावः वाणिज्यम गंगा के गहरे जल में मछलियाँ, कछुए, मगरमच्छ ऐसे बहुत प्रकार के प्राणी रहते हैं। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाहाः परोपकाराय सतां विभूतयः। पिबन्ति पापाने धातुः लट्लकार प्रथम पुरुषः बहुवचनं नद्यः ईकारान्तः स्त्रीलिङ्गः नदी शब्दः प्रथमा विभक्तिः बहुवचनं स्वयं अव्ययः एव अव्ययः न अव्ययः अम्भः सकारान्तः नपुंसकलिङ्ग अम्भस् शब्दः द्वितीया विभक्तिः एकवचनं स्वयं अव्ययः न अव्ययः खादन्ति खाद्रिभक्षणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं फलानि अकारान्तः नपुंसकलिङ्ग फलशब्दः द्वितीया विभक्तिः बहुवचनं वृक्षाः अकारान्तः पुल्लिङ्गः वृक्षशब्दः प्रथमा विभक्तिः बहुवचनं न अव्ययः अदन्ति अदभक्षणे धातुः लट्लकार प्रथमपुरुषः बहुवचनं सस्यं अकारान्तः नपुंसकलिङ्ग सस्य शब्दः द्वितीया विभक्तिः एकवचनं खलु अव्ययः वारिवाहाः अकारान्तः पुल्लिङ्गः वारिवाह शब्दः प्रथमा विभक्तिः बहुवचनं परोपकाराय अकारान्तः पुल्लिङ्गः परोपकार शब्दः चतुर्थी विभक्तिः एकवचनं सतां तकारान्तः पुल्लिङ्गः सत् शब्दः षष्ठी विभक्तिः बहुवचनं विभूतयः इकारान्तः पुल्लिङ्गः विभूति शब्दः प्रथमा विभक्तिः बहुवचनं नद्यः स्वयमेव अम्भः न पिबन्ति वृक्षाः स्वयं फलानि न खादन्ति वारिवाहाः सस्यं न अदन्ति सतां विभूतयः परोपकाराय वारिवहति इति वारिवाहः ते वारिवाहाः परस्य उपकारः परोपकारः तस्मै परोपकाराय नदी स्वयं ही जल नहीं पीते हैं वृक्ष स्वयं ही फल नहीं खाते हैं मेघ स्वयं ही फसल नहीं खाते हैं सज्जनों का ऐश्वर्य परोपकार के लिए होता है इति